हरिः ओम। श्री हरिगुरुभ्यो नमः। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमस्मरणात् भवेत्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्री देवेन्द्रतीर्थस्वामी गुरुभ्यो नमः। श्री सुधीन्द्रतीर्थस्वामी गुरुभ्यो नमः। श्री संयमीन्द्रतीर्थस्वामी गुरुभ्यो नमो नमः। नाहं कर्ता हरिः कर्ता, नाहं कर्ता हरिः कर्ता। आयचे सुरवेचे श्लोको धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः। धर्मगुप् धर्मकृत् धर्मी धर्मगुप् धर्मकृद्धर्मी। तांत भितर तिनी नांव आसा, धर्मगुप्प धर्मकृत धर्मी। धर्मगुप् धर्मकृत धर्मी धर्मगुप् धर्मकृत धर्मी सदसत्क्षरमक्षरं सत् असत् क्षरम् अक्षरं सत् असत् सदसत् क्षरम् अक्षरं क्षरमक्षरं सदसत् क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः। अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः। गभस्तिनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृत् गुरुः। आदिदेवो महादेवो देवेशो देवभृत् गुरुः। उत्तरो गोपतिः गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। उत्तरो गोपतिर्गोप्ता गोपतिर्गोप्ता गोपतिः गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता शरीरभूतभृत् भोक्ता भूतभृत् भोक्ता भूतभृद्भोक्ता जतते कपीन्द्रो भूरिदक्षिणः। सोमपो अमृतपः सोमः पुरुजित् पुरुषोत्तमः। विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः। सोमपो अमृतपः सोम तै सोमपो जातरेक एस मार्कस मागीर मृतप म्हणून ते सोमपो मृतप म्हणुकाची चुकी जाता। सोमपो अमृतपः तो अमृत, तो अमृत न्हय अमृत, तशें जावन सोमपो अमृतपः सोमः पुरुजित् पुरुषोत्तमः। विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः। त्रिपदः त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदः त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदः त्रिदशाध्यक्षो। त्रिपदः त्रिदशाध्यक्षो। ತ್ರಿಪದಸ್ತ್ರಿದಶಾಧ್ಯಕ್ಷೋ ಒಟ್ಟು ಕೊರ್ಮಜಿತಂಜತ. ತ್ರಿಪದಃ ತ್ರಿದಶಾಧ್ಯಕ್ಷೋ ಮಹಾಶೃಂಗಃ ಕೃತಾಂತಕೃತ್. अन्य श्लोको. महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तः चक्रगदाधरः। वेदाः स्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। वेदाः स्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। अन्य श्लोको. भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः। भगवान् भगहानन्दी वनमाली हलायुधः। भगवान् भगः भगः आनन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः। ज्योतिः आदित्यः जलते एक्क नावदिक्कुनु ज्योतिरादित्यः सहिष्णुः गतिसत्तमः। आणि वरलेल पाहिजे दिसा आमी पळोवया. आजी संगेले सर्वै परमात्माले गुरुंगेल चरणारविंदा समर्पण करता. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत। श्रीहरि कृष्णार्पणमस्तु। नाहं कर्ता हरिः कर्ता, नाहं कर्ता हरिः कर्ता।